तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम्। सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम्। यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम्। तेजसाप्यायिता यस्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम्। सर्वतोमुखता येन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखम्। नृभावन्तु प्रपन्नानां हिनस्ति च सदारुजम् नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम्। यस्माद्बिभ्यति वातार्क ज्वलनेन्द्राः संवृत्यवः भयं तनोति पापानां भीषणं तं नमाम्यहम्। परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम्। यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदासार्धं मृत्यु नमाम्यहम्। यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम्। आत्मभावं समुत्क्षिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणम्। नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः। इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत्। इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत्। तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम्। सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम्। यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम्। तेजसाप्यायिता यस्य
ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम् सर्वतोमुखतायेन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदारुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद्बिभ्यति वातार्क ज्वलनेन्द्राः संमृत्यवः भयं तनोति पापानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदासार्धौ मृत्यु नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुच्छिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणं नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम् सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम् सर्वतोमुखतायेन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदारुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद्बिभ्यति वातार्क ज्वलनेन्द्राः संमृत्यवः
भयं तनोति पापानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदासार्धं मृत्यु नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुत्क्षिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणम् नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम् सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम् सर्वतोमुखतायेन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदारुजं नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद्बिभ्यति वातार्क ज्वलनेन्द्राः संमृत्यवः भयं तनोति पापानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदासार्धं मृत्यु नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम्
आत्मभावं समुच्छिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणम् नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् तिरश्चामपि यो राजा समवायं समीयुषां तथा सुग्रीवमुख्यानां यस्तं वन्द्यं नमाम्यहम् सकृदेव प्रसन्नाय विशिष्टायैव राज्यदः विभीषणाय यो देवस्तं वीरं प्रणमाम्यहम् यो महापुरुषो व्यापी महाब्दौ कृतसेतुकः स्तुतो येन जटायुश्च महाविष्णुं नमाम्यहम् तेजसाप्यायितायिष्य ज्वलन्ति ज्वलनादयः प्रकाशते स्वतन्त्रो यस्तं ज्वलन्तं नमाम्यहम् सर्वतोमुखतायेन लीलया दर्शितारणे राक्षसेश्वरयोधानां तं वन्दे सर्वतोमुखम् नृभावन्तु प्रपन्नानां हिनस्ति च सदारुजम् नृसिंहतनुमप्राप्तो यस्तं नृसिंहं नमाम्यहम् यस्माद्बिभ्यति वातार्क ज्वलनेन्द्राः संवृत्यवः भयं तनोति पापानां भीषणं तं नमाम्यहम् परस्य योग्यतां वीक्ष्य हरते पापसन्ततिं पुरस्य योग्यतां वीक्ष्य तं भद्रं प्रणमाम्यहम् यो मृत्युं निजदासानां मारयत्यति चेष्टदः तत्रापि निजदासार्धं मृत्यु नमाम्यहम् यत्पादपद्मप्रणतो भवत्युत्तमपुरुषः तमीशं सर्वदेवानां नमनीयं नमाम्यहम् आत्मभावं समुच्छिप्य दास्यं चैव रघुत्तमं भजेऽहं प्रत्यहं रामं ससीतं सह लक्ष्मणम् नित्यं श्रीरामभक्तस्य किङ्करायमकिङ्कराः शिववत्यो दिशस्तस्य सिद्धयस्तस्य दासिकाः इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं पठेदनुदिनं यस्तु स रामे भक्तिमान् भवेत् इदं हनुमता प्रोक्तं मन्त्रराजात्मकं स्तवं
पठेदनुदिनं यस्तु सदा मे भक्तिमान् भवेत् इति हनुमत्कल्पे श्रीहनुमन्त्रराजात्मक स्तवराजः सम्पूर्णः।